गणपतिगो हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणस्पत आनशृण्वन्नोतिभिः सीदसादरम् प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामभित्र्यवतु श्रीमहागणाधिपतये नमः श्रीमहासरस्वत्यै नमः श्रीगुरुभ्यो नमः हरिः ओम् अमुष्मिन् लोके नेनीयेन यत् कुसीदमप्रदीप्तम् मयि अप्रदीप्तमित्यप्रदीप्तं मयीति उपौषधीह एव सन्नयमं कुसीदन्निरवदाय नृणः निरवदायेतिनिः अवदाय सुवर्गं लोकमिति सुवहागं लोकमेति यदि मिश्रमिव चरेदञ्जलिना सक्तोन्प्रदाव्ये जुहुयादाव्य इति प्रादाव्ये जुहुयादेशः वै अग्निर्वैश्वानरः यत्प्रदाव्यः प्रदाव्य इति प्रादाव्यः स एवैनं एकाष्टकायामपूपम् एकाष्टकायामित्येका अष्टकायामपूपम् चतुश्शरावम् भक्त्वा चतुश्शरावमिति चतुःश्रावम् मत्वा प्रातरेतेन कक्षमुपौषेद्यदि दहति पुण्यसमम् भवति पुण्यसममिति पुण्यसमम् भवति यदि न दहति पापसमम् पापसममेतेन पापसममिति पापसमम् एतेन ऋषयः पुरा विज्ञानेन दीर्घसत्रम् विज्ञानेनेति विज्ञानेन दीर्घसत्रमिति दीर्घसत्रम् उपयन्ति यः उपद्रष्टारमुपश्रोतारम् उपद्रष्टारमित्युपद्रष्टारम् उपश्रोतारमनुख्यातारम् उपश्रोतारमित्युपश्रोतारम् अनुख्यातारम् विद्वानुख्यातारमित्यनुख्यातारम् विद्वानुयजते सममुष्मिन् लोके लोकैष्टापूर्तेन गच्छते पूर्तेन गच्छते निर्वै उपद्रष्टा वायुः उपद्रष्टेत्युपद्रष्टा वायुरुपश्रोतादित्यः आदित्योनुख्यातानुख्यातेत्यनुख्यातानुयः य एवं
विद्वान् यजते यजते सममुष्मिन् अमुष्मिल्लोके लोक इष्टापूर्तेन इष्टापूर्तेन गच्छते पूर्तेनेतीष्टापूर्तेन गच्छते अयन्नः नो नभसा पुरः पुर इति अग्निर्वै नभसा पुरः पुरोऽग्निर्वन्निमेव एव तत् आहैतत् तन्मे मे गोपाय गोपायेति त्वं वन्नः नभसः नभसस्पते वायुः वायुर्वै नभसः नभसस्पतिः वायुं वायुमेव एव तत् आहैतत् तन्मे गोपाय गोपायेति देव सर्गस्फानेति सर्गस्फानेति संस्फानायाः असौ वै आदित्यः आदित्यो देवः देवः सर्गस्फानः स्फान आदित्यं सर्गस्फान इति संस्फानः आदित्यमेव एव तदाह हैतद् एतन्मे गोपाय गोपायेति युवानं परिवह ददामि तेन क्रीडन्ति क्रीडन्तिश्चरता प्रियेण प्रियेण शाप्तजनुषा सुभागाः इति सोभागाः रायस्पोषेण समिषामदेवा देमेति मदेमा महिम्न उता चक्षुषे ते मरुतां पितः तदहं गृह्णामि गृह्णामि अनुमन्यस्व सुयजायजामा सुयजेति सुयजामजुष्टं देवानामिदमस्तु हव्यमिति हव्यम् देवानामेषः एष उपनाः आसीत् इत्युपनाः आसीदपाङ्गर्भः ओषधीषु न्यक्त इति अक्तः सोमस्य द्रप्समवृणीत पूषा बृहन्नद्रिरभवत् अभवत्तत् एषामित्येषा वत्सानां पतिः ह्रियानामथो पिता यथो गर्गराणामिति गर्गराणाम् स्वजरायो प्रतिधुक् पीयूषः पीयूष आमिक्षामस्तु घृतमस्य अस्य रेतः इति रेतः गावः गावो वृणता राज्यायत्वा मरुतः मरुतस्वर्का इति सो अर्काः क्षत्रस्य ककुभिः शिश्रियाणस्ततः उग्रः उग्रो वसूनीति वसूनीत्यर्थेन वैर्थेनेति विरुद्धेन एषः
एष पशुना पशुना यजते यस्यैतानि एतानि न क्रियन्ते क्रियन्त एषः अतो वै समृद्धेन यजते समृद्धेनेति समृद्धेन यजते यस्यैतानि एतानि क्रियन्ते क्रियन्त इति क्रियन्ते सूर्यो देवः देवो दिविषद्भ्यो धाता दिविषद्भ्य इति दिविषद्भ्यः धाता क्षत्राय वायुः प्रजाभ्यः इति प्रजाभ्यः बृहस्पतिस्त्वा प्रजापतये ज्योतिष्मती प्रजापतय इति प्रजापतये ज्योतिष्मतीं जुहोतु यस्यास्ते हरितो गर्भः गर्भोऽथो अथो योनिः इत्यथो योनिर्हिरण्ययी हिरण्ययी अङ्गान्यः कृता यस्यैतान् देवैः समजीगममित्यधीगमम् वर्तनेति निवर्तयेन्द्रेन्द्रनर्दबुधेति नर्दबुधा भूम्याश्च तस्रः प्रदिशः प्रदिशस्ताभिः इति प्रदिशः वर्तया पुनः पुनः विदिगवीन्यौ मातरं च पुत्रं च गर्भं च जरायु च महिस्ते अस्तु रुद्रप्सो विश्वरूपः रुद्रप्स इत्युरुद्रप्सः इन्दुः विश्वरूप इति विश्वरूपः पवमानः पवमानो धीरः आनञ्ज गर्भमिति गर्भम् एकपदी द्विपदी एकपदीत्येकपदी द्विपदी त्रिपदी द्विपदी त्रिपदी चतुष्पदी त्रिपदी चतुष्पदी पञ्चपदी चतुष्पदीति चतुःपदी पञ्चपदी षट्पदी पञ्चपदीति पञ्चपदी षट्पदी सप्तपदी षट्पदीति षट्पदी सप्तपद्यष्टापदी सप्तपदीति सप्तपदी अष्टापदी भुवना अष्टापदीत्यष्टापदी भुवनानो अनुप्रथता स्वाहा स्वाहा महीद्यो पृथिवी च इमै यज्ञं मिमिक्षतामिति मिमिक्षतान्नः भरीमभिः इदं वा आस्ये हविः प्रियमिन्द्र बृहस्पति इतीन्द्र बृहस्पति मदः मदश्च
शस्यते शस्यत इति शस्यते अयं वां परिशिच्यते शिच्यते सोमः सोम इन्द्र बृहस्पति इन्द्र बृहस्पति इन्द्र बृहस्पति चारुर्मदाय मदाय पीतये पीतय इति पीतये अस्मे इन्द्र बृहस्पति अस्मे इत्यस्मे इन्द्र बृहस्पति रयिम् इन्द्र बृहस्पति इन्द्र बृहस्पति रयिन्धत्तम् भक्तकं शतग्विनम् शतग्विनमिति शताग्विनम् अश्वावन्तकं सहस्रिणम् अश्वावन्तमित्यश्वावन्तम् सहस्रिणमिति सहस्रिणम् बृहस्पतिर्नः परिपातु पश्चात् उत्तरस्मादधरादरस्मादित्युदरस्मात् अधरादघायोरित्यघायोः पुरस्तादुतामध्यतः मध्यतो नः सखिभ्यः सखिभ्यो वरिवः सखिभ्य इति सखीभ्यः वरिवः कृणोतु त्विति कृणोतु विश्वग्वातजोतासः वातजोतासो अग्ने वातजोतास इति वातजोतासः भामासः भामासः शुचे शुचयः शुचयश्चरन्ति चरन्ति चरन्ति रक्षासो दिव्या रक्षास इति दुवि रक्षासः दिव्यानवग्वाः वनन्ति धृषता शता रुजन्तः इति रुजन्तः वामग्ने मानुषी मानुषीरीडते विषः विशोहोत्राविदम् होत्राविदम् विविचिम् होत्राविदमिति होत्राविदम् विविचिकुं रत्नधातमम् विविचिमिति विचिम् रत्नधातममिति रत्नधातमम् गुहासन्तम् सन्दगुं सुभगा विश्वदर्शतम् भगेति सोभगा विश्वदर्शतन्तु विश्वणसम् विश्वदर्शतमिति विश्वदर्शतम् विश्वणसगो सुयजम् सुयजम् घृतश्रियम् सुयजमिति सुयजम् घृतश्रियमिति घृतश्रियम् धाता ददातु ददातु नः रयिमीशानः ईशानो जगतः बृहस्पतिः पतिः सदः पूर्णेन पूर्णेन वावनत् वावनदिति वावनत् प्रजायाः प्रजाया उत प्रजाया इति प्रजायाः ईशे ईशे धाता इदं विश्वम् विश्वम् भुवनम् भुवनम् जजाना जानेति जजाना धाता पुत्रम् पुत्रं यजमानाय यजमानाय धाता तस्मै तस्मात् हव्यम् घृतवत् घृतवद्विधेम घृतवदिति घृतावत् विधेमेति विधेम धाता ददातु ददातु नः रयिम् प्राचीन् जीवातुम् जीवातुमक्षितामित्यक्षिता देवस्य धीमहि सुमतिम् सुमतिगो सत्यराधसः सुमतिम् सत्यराधस इति सत्याराधसः ददातु ददातु दाशुषे दाशुषे वसूनि प्रजाकामाय प्रजाकामाय मीढुषे
प्रजा कामायेति प्रजा कामाय ईदृशे दुरोणे द्रोण इति दुः ओने तस्मै देवाः देवा अमृताः संययन्तां विश्वे देवासः देवासो अदितिः सजोषा इति स जोषाः अनुनः अद्यानुमतिः अनुमतिर्यज्ञम् अनुमतिरित्यनुमतिः यज्ञम् देवेषु मन्यतामिति मन्यताम् व्यवाहनः व्यवाहनो भवता व्यवाहन इति हव्यवाहनः दाशुषे मयः मय इति मयः अनुमते त्वम् अनुमत इत्यनुमते त्वम् मन्यासै शञ्चनः कृधीति दक्षायनः मोहिनो प्राणः आयुगुंषितारिषः इति तारिषः अनुमन्यमाना प्रजावन्तम् मन्यमानेत्यनुमन्यमाना प्रजावन्तगुं रयिम् प्रजावन्तमिति प्रजावन्तम् रयिमक्षीयमाणम् अक्षीयमाणमित्यक्षीयमाणम् तस्मै वयमोहेणसि मापि भूमसानः देवी सुहवा शर्मा सुहवा शर्म यच्छतु यच्छतु यस्यामिदम् प्रदिशि यत् प्रदिशि विरोचतेऽनुमतिम् विरोचत इति विरोचते अनुमतिम् प्रति अनुमतिमित्यनुमतिम् प्रतिभूषन्ति भूषन्त्यायवः आयव इत्यायवः यस्या उपस्थः उपस्थ इत्युपस्थः अन्तरिक्षगुंसानः देवी सुहवा शर्मा सुहवेति सुहवा शर्म यच्छतु यच्छतु कामहं सुहवा सुहवागुं सुष्टुति सुहवामिति सुहवा स्तुति हुवे स्तुति शृणोतु नः सुभगा बोधतु सुभगेति सुभगा बोधतुत्मना त्वपः सूच्याच्छिद्यमानया ददातु वीरगुं शतदाय मुख्यम् शतदायमिति शतादाय मुख्यमित्युख्यम् यास्ते रागे सुमतयः सुपेशसः मतय इति सुमतयः सुपेशसो याभिः सुपेशस इति सुपेशसः याभिर्ददासि दासुषे वसूनीति वसूनि याभिर्नः अद्य सुमनाः उपागहि सुमना इति सुमनाः उपागहि सहस्रपोषम् उपागहि आगहि सहस्रपोषगुं सुभगे सहस्रपोषमिति सहस्रपोषम् सुभगे रराणा इति सुभगे रराणेति रराणा वालिया सुपाणिः पाणिरिति सुपाणिः
अहगुं सुभगा सुभगां विद्मनापसं सुभगामिति सुभगां विद्मनापसमस्मिन् विद्मनापसमिति विद्मना अपसम् अस्मिन् यज्ञे यज्ञे सुहवा सुभगां जो हवीमि सुहवामिति सुहवा जो हवीमीति जो हवीमि ददातु श्रवणं श्रवणं पितॄणां तस्यास्ते देवी हविषा हविषा विधेम विधेमेति विधेमा देवानामृतस्य अमृतस्य पत्नी पत्नी हव्या हव्यानः अस्य हविषः हविषश्चिकेतो चिकेत्विति चिकेतो दाशुषे दाशुषे किरतु किरतु भूरि भूरि वामं वामगोरायः वायस्पोषम् पोषं चिकितुषे चिकितुषे दधातु दधात्विति दधातु ॐ विवै एतस्य यज्ञः यज्ञरध्यते यस्य हविः हविरतिरिच्यते अतिरिच्यते सूर्यः अतिरिच्यत इत्यतिरिच्यते सूर्यो देवः देवोदिविषद्भ्यः दिविषद्भ्य इति दिविषद्भ्य इति दिविषद्भ्यः इत्याह बृहस्पतिना बृहस्पतिना च देवास्य प्रजापतिना प्रजापतिना च प्रजापतिनेति प्रजापतिना यज्ञस्य व्यर्थम् व्यर्थमपि व्यर्थमिति विरुद्धम् अपि वपति रक्षागुंसि रक्षागुंसि वै एतत् पशुगुं सचन्ते यत् एकदेवत्यः एकदेवत्य आलब्धः एकदेवत्य इत्येका देवत्यः आलब्धो भूयान् आलब्ध इत्यालब्धः भूयान् भवति भवति यस्यास्ते हरितः हरितो गर्भः इति देवत्रा देवत्रेति देवत्रा गमयति रक्षसामपहत्यै अपहत्या इत्यपहत्यै वर्तनवर्तया ब्रह्मणैव वर्तयति अग्निमिति यथा यजुः यथा यजुरेव यजुरिति यथा यजुः एतद् रुद्रप्सः रुद्रप्सो विश्वरूपः रुद्रप्स इत्युरुद्रप्सः विश्वरूप इन्दुः विश्वरूप इति विश्वरूपः इन्दुरिति प्रजा वै प्रजेति प्रजा पशवः इन्दुः प्रजया प्रजवेदि प्रजया एनं पशुभिः पशुभिरिति पशुभिः समर्थयति अर्थयति दिवं वै एतत् यज्ञस्य व्यर्थं गच्छति युद्धमिति विरुद्धम् गच्छति पृथिवी पृथिवीमतिरिक्तम् अतिरिक्तं तत् अतिरिक्तमित्यतिरिक्तम् तद्यत् शमये समयेतार्तिम् आर्चेत् यजमानः यजमानो महीद्यो पृथिवी च महीद्याः
पृथिवीभ्यामेव पृथिवीभ्यामिति द्यावा पृथिवीभ्या यज्ञस्य व्यर्थम् च व्यर्थमिति विरुद्धम् अतिरिक्तम् च अतिरिक्तमित्यतिरिक्तम् शमयति आर्तिमार्च्छति यजमानः भस्मनाभिसमूहति स्वगाकृत्यै अथो स्वगाकृत्या इति स्वगाकृत्यै अथो अनयोः अथो इत्यथो अनयोर्वै एषः एष गर्भः नयोः एवैनम् दधाति यदभद्येदति अभद्येदित्यवाद्येत प्रेचयेद्यत् भद्येत् पशोः भद्येदित्यवाद्ये पशोरालब्धस्य आलब्धस्य नालब्धस्येत्यालब्धस्य नावाद्येत् पुरस्तात् पुरस्तान्नाभ्या अन्यत् अन्यद्येदित्यवाद्येपरिष्टादन्यत् पुरस्तादन्यत् प्राणः उपरिष्टाद उपरिष्टादपानः पानो यावान् पान इत्यपानः यावानेव पशुः पशुस्तस्यावद्यति विष्णवे विष्णवे शिपिविष्टाय जुहोति विष्टायेति शिपिविष्टाय जुहोति यत् यज्ञस्यातिरिच्यते अधिरिच्यते यः अतिरिच्यत इत्यतिरिच्यते यः पशोः पशोर्भूमा भूमाया पुष्टिः पुष्टिस्तद् विष्णुः शिपिविष्टः शिपिविष्टोऽतिरिक्ते विष्ट इति शिपिविष्टः अतिरिक्त एव अतिरिक्त इत्यतिरिक्ते एवातिरिक्त अतिरिक्तम् दधाति अतिरिक्तमित्यतिरिक्तम् दधात्यतिरिक्तस्य अतिरिक्तस्य शान्ति अतिरिक्तस्येत्यतिरिक्तस्य शान्त्या प्रोढिरण्यम् अष्टाप्रोडित्यष्टाप्रोटो हिरण्यम् दक्षिणाष्टापदी अष्टापदीः अष्टापदीत्यष्टापदी एषात्मा आत्मानवमः पशोराप्त्यै आप्त्यान्तरकोशे अन्तरकोश उष्णीषेण अन्तरकोश इत्यन्तः कोशे उष्णीषेणाविष्टितम् आविष्टितम् भवति आविष्टितमित्याविष्टितम् भवत्येवम् एवमिव हि पशुः पशुरुल्पम् उल्पमिव चर्म कर्मेव मागुंसम् मागुंसमिव अस्थिव यावानेव एव पशुः पशुस्तम् तमाप्त्वा अवरुन्धे यस्यैषा यज्ञे प्रायश्चित्तिः क्रियते यत इष्ट्वा वसीयान् भवति भवतीति भवति आवायो वायो भूषा वायो इति वायो शुचिपाः शुचिपा शुचिपा इति शुचिपाः उपनः सहस्रम् सहस्रन्ते नियुत
नियुतः नियुतो विश्ववारा नियुत इति नियुतः विश्ववारेति विश्ववारा उपोते उपो इत्युपो ते अन्धः अन्धो मध्यम् मध्यमयामि अयामि यस्य देवा देवदधिषे पूर्वपेयम् पूर्वपेयमिति पूर्वपेयम् आपूत्यैत्वा आकूत्या इत्याकूत्यै कामाया कामाय त्वा समृद्धे समृद्धे त्वा समृद्ध इति समृद्धे किराते मनः प्रजापतये प्रजापतये स्वाहा प्रजापतय इति प्रजापतये स्वाहा किक्किटाते प्राणं वायवे प्राणमिति प्राणं वायवे स्वाहा स्वाहा किक्किटाते चक्षुः सूर्याय स्वाहा किक्किटाते श्रोत्रम् द्यावा पृथिवीभ्यः स्वाहा द्यावा पृथिवीभ्यामिति द्यावा पृथिवीभ्यः किक्किटाते वाचको सरस्वत्यै स्वाहा स्वाहा त्वं तुरीया वशिनी वशासि सकृद्यत मनसा गर्भः अशयदित्यशयद त्वं वशिनी गच्छ देवान् सत्याः सन्तो यजमानस्य कामाः इति कामाः अजासि अधिष्ठा पृथिव्या पृथिव्या गुंसीदा ऊर्ध्वान्तरिक्षमुपतिष्ठस्व बृहद्भा इति भाः तन्वन्नरसः भानुमनो ज्योतिष्मतः पथः रक्षा कृतार्पणम् वयता जोगुवामपः मनोहर जनया दैव्यम् जनमिति जनम् मनसो हविरसि प्रजापतेर्वर्णः प्रजापतेरिति प्रजापतेः वर्णो गात्राणान्ते गात्रभाजः गात्रभाजो भूयास्मात् इति गात्रभाजः भूयास्मेति भूयास्मादिमे सहास्तास्तान्ते वायुः वायुर्वीयते गर्भम् ते इति ते गर्भमदधातान्तम् सोमः प्राजनयदग्निः अग्रसतसः एतम् प्रजापतिराग्नेयम् प्रजापतिरिति प्रजापतिः अष्टाकपालमपश्यत् अष्टाकपालमित्यष्टाकपालम् अपश्यत्तम् तन्मिहिरवपत् तेनैव
तेनामग्ने अग्नेरभिः क्रीणात् तस्मात् अप्यन्यदेवत्या मालभमानः देवत्यामित्यन्या देवत्या ज्ञेयम् आलभमान इत्या लभमानः ज्ञेयमष्टाकपालम् अष्टाकपालम् पुरस्तात् अष्टाकपालमित्यष्टाकपालम् पुरस्तान्निः निर्वभेदग्ने निष्क्रिया निष्क्रियेति निःक्रिया लभते यत् वायोः अज एकपादुदगात् पुरस्तात् विश्वभूतानि प्रतिमोदमानः तस्य देवाः प्रसवयन्ति सर्वे प्रोष्ठपरासो अमृतस्य गोपाः विभ्राजमानः समिधान उग्रः आन्तरिक्षमरुहदगन्या तवो सूर्यम् देवमजमेकपादम् प्रोष्ठपदासो अनुयन्ति सर्वे श्रियः कान्ताय कल्याणनिधये